ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीश सुधामूर्ति सुधागात्रसुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेज जगतां भयकृत्सदा वृष्टिकृदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्ष सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्ष शिवप्रियः मन्दचारप्रसन्नात्मा पीडां हरतु मे शनि महाशीरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेश्यश्च पीडां हरतु मे शिखी अनेकरूपवर्णैश्च शतशोथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः इति नवग्रहपीडाहरस्तोत्रं सम्पूर्णम्।